इति श्री रावण रचित श्री शिव तांडव स्त्रोतम। जटाटवी गलत जल प्रवाह पावित स्थले गले वलंब्य लंबितां भुजंग तुंग मालिकां रमद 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 रमन निनाद वडमर्वयं चकार चंड तांडवं तनोतु नः शिव शिवम। जटाकटाह संभ्रम भ्रमण निलिंप निर्जरी विलोलवीची वल्लरी विराजमान मूर्गनी धगत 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 जवल ललाट पट्ट पावके किशोर चंद्रशेखरे रति प्रतिक्षणं मम धरा धरेन्द्र नंदिनी विलास बंधु बंधुरस स्फुरद्दिगंत संतति प्रमोदमान मानसे कृपा कटाक्ष धोरणि निरुद्ध दुर्धरापदि क्वचित् दिगंबरे मनो विनोद मे तु वस्तुनि जटाभुजंग पिंगल स्फुरत्फणा मणिप्रभा कदम्ब कुम्म कुम्म द्रव्यलिप्त दिग्वधूमुखे मदान्ध सिंधु रस्फुरत् गृत्तरीय मेदुरे मनोविनोद मद्दुतं बिभर्तु भूत भर्तरि सहस्रलोचन प्रभुत्य शेषलेख शेखर प्रसून धूलि धोरणि विंदुशरांद्रिपीठ भुव भुजंगराज मालया निबद्ध जाट जूटक श्रिये चिराय जायतां चकोर बंधु शेखर ललाट चत्वरज्वल धनंजय स्फुलिंगभा निपित्त पंचसायकं नमन् निलिम्प नायकं सुधामयु खलेखया विराजमान शेखरं महाकपालि संपदे शिरोजटाल मस्तुन कराल बाल पट्टिका दगद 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 जवल धनज्जयाहुति कृत प्रचंड पंचसायके धराधरेन्द्र नंदिनी कुचाग्र चित्र पत्रक प्रकल्पनेक शिल्पिनी त्रिलोचने रतिर्मम नवीन मेघ मंडली निरुद्ध दूर दर्स्फुरत गुहु निशीति नितिमः प्रबंध बंध कंदर निलिम्प निर्जरिधर स्तनोतु कृति सिंदूर कला निदान बंधुर श्रियं जगद्दुरंदर प्रफुल्ल नील पंकज प्रपंच कालिम प्रभा वलंबि कंठ कंदली रुचि प्रबंध कंदरम स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदांत कच्छिदं तमंत कच्छिदं भजे अखर्व सर्व मंगला कला कदंब मंजरी रसप्रवाह माधुरी विजुंबणा मधुव्रतम स्मरांतकं पुरांतकं भवांतकं मखांतकं गजांतकांतकांतकं तमंतकांतकं भजे जयत्वदभ्र विभ्रम भ्रमद्भुजंगमस्वस्व द्विनिर्गमत्क्रम स्फुरत् कराल बाल हव्यवा द्विमिद द्विमिद द्विमिद्वनन मृदंग तुंग मंगल ध्वनिक्रम प्रवर्तित प्रचंड तांडव शिव स्पृशद्विचित्र तल्पयो भुजंगमोत्की कस्त्रजो गरिष्ठ रत्न लोष्टय सुहद्विपक्ष पक्षयो कृष्णारविंद चक्षुषो प्रजामहि महेन्द्रयो समं प्रवर्ति यन्मनः कदा शिवं भजाम्यहं कदा निलिम्प निर्जरी निकुंज कोटरे वसन विमुत्क दुर्मति सदा स्थिरस्थमंजलि वहन विमुत्कलोल लोचनो ललाम बाल लग्नक शिवेति मंत्रमुच्चरन् कदा सुखी भवाव्यहम् इमं हि नित्यमेव मुत्कमुत्तमोत्तमं स्तवं पठन् स्मृवन् भुवन् नरो विशुद्धमेति सन्ततं हरे गुरो सुभक्तिमासु यातिनां यथागति विमोहिनां हि देहिनां सुशंकरस्य चिन्तनम्। पूजावसान समय दशवक्त्रगीतं यः शम्भु पूजन परं पठति प्रदोषे तस्य स्थिरां रथगजेन्द्रतुरङ्गयुक्तां लक्ष्मी सदैव सुमुखी प्रददाति शंभु। नीलेश धीरूभाई जिकादराना। ओम नमः शिवाय।